नमो भगवते वासुदेवाय। तृतीयस्कन्धः अद चतुर्विंशतितमोऽध्यायः। मैत्रेय उवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुशालिनीमाह शुक्लाभिव्याहृतं स्मरन् ऋषिरुवाच माखिदो राजपुत्रीर्थम् आत्मानं प्रत्यनिन्दिते भवगवात्स्ते क्षरो गर्भम् अधूरां सम्प्रपश्यते धृतव्रतासि भद्रं ते दमेन नियमेन च तपोद्रविणदानैश्च श्रद्धया चेश्वरं भज सत्त्वयाराधितः शुक्लो वितन्वन्मामकं यशः चेता ते हृदयग्रन्थिम् अदौदर्यो ब्रह्मभावनः। मैत्रेय उवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूढस्थम् अभजद्गुरुम् तस्यां बहुतिथे काले भगवान् मधुसूदनः कार्दमं वीर्यम् आपन्नो जज्ञेऽग्निग्रीवदारुणी अवादयंस्तदा व्योम्नि वादित्राणि खनाखनाः गायन्ति तं स्म गन्धर्वा नृत्यं द्यप्सरसो मुदा पेदुः सुमनसो दिव्याः केचरैरप्रवर्जिताः प्रसेदुश्च दिशः सर्वा अम्भासि च मनांसि च तत्कर्दमाश्रमपदं सरस्वत्या परिश्रितं स्वयं भूसाकमृषिभिर्मरीचादिभिरभ्यजाद् भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुघ्न तत्त्वसङ्ख्यान विज्ञप्त्य जातं विद्वानजस्वराट् सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितं प्रह्यह्यमाणैः सुरभिः कर्दमं चेदमभ्यदात् ब्रह्म उवाच त्वय्या मे पचितिस्ताद कल्पिता निर्व्यलीकतः यन्मे सञ्जगृहे वाक्यं भवान् मानदमानयन् एतावत्येव शुश्रूषा कार्यापि तरि पुत्रकैः बाढमित्यनुमन्येद गौरवेण गुरोर्वचः इमा दुहितरः सभ्य तव वत्ससु मध्यमाः सर्गमेदं प्रभावैः स्वैर्बृंहयिष्यन्त्यनेकदाः आदस्त्वं ऋषिमुख्येभ्यो यथा शीलं यथा रुचि आत्मजा परिदेह्यद्य विस्तृणीहि यशो भुवि वेदाहमाद्यं पुरुषम् अवतीर्णं स्वमायया भूतानां शैवधिं देहं बिभ्राणां कपिलं मुने ज्ञानविज्ञानयोगेन कर्माणामुद्धरन् जडाः हिरण्यकेशपद्माक्षः पद्ममुद्रापदाम्बुजः एष मानविते गर्भं प्रविष्टः कैडभार्ददः अविद्यासंशयग्रन्थिं चित्वा गां विरचरिष्यति अयं सिद्धगणाधीश साङ्ख्याचार्यै सुमसम्मदः लोके कपिल इत्याख्यां गन्धाते कीर्तिवर्धनः। मैत्रेय उवाच तावाश्वास्य जगत्स्रष्टा कुमारैः सख नारदः हंसो हंसेन यानेन त्रिधाम परमं ययौ गदेशदधृतौ क्षत्तः कर्दमस्तेन चोदितः यदोदितं स्वदुहित्यः प्रादाद्विसृज्यतां तदः मरीचये कलां प्रादात् असूयामधात्रये श्रद्धामङ्गीरसे यच्छत् पुलस्त्याय हविर्भुवं पुलहाय गतिं युक्तां क्रतवे च क्रियां सतीं ख्यादिं च भृगवे यच्च वसिष्ठाया अरुन्धतीम् अधर्वेणा ददाच्छान्तिं यया यज्ञो वितन्यदे विप्रर्षभान् कृतो द्वाहान् सदारान् समलालयद् ततस्तर्षयक्षत्तः कृतदारा निमन्त्र्यतं प्रादिष्टन्नन्दिमापन्नाः स्वं स्वमाश्रममण्डलम् सा च वार्तीर्णं त्रियुगम् आज्ञाय विबुधर्षभं विविक्त उपसङ्गम्य प्रणम्य समभाषत अकोपापच्यमानानां निरये स्वैर्यमङ्गलैः कालेन भूयसा नूनं प्रसीदन्तीह देवताः बहुजन्म विपक्वेन
सम्ययोग्यः समाधिना द्रष्टुं यदन्ते यदयः शून्यागारेषु यत्पदं स एव भगवानद्य हेळनं न गण्यः गृहेषु जातो ग्रामाण्यां यस्वानां पक्षपोषणः स्वीयं वाक्यमृदं कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवान् ज्ञानं भक्तानामानवर्धनः तान्येव तेभिरूपाणि रूपाणि भगवत्स्तवः यानि यानि च रोचन्ते स्वजनानामरूपिणः त्वां सूरिभिस्तत्त्वभूस्तदयाधा सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्ययशोबोध वीर्यश्रिया पूर्तमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवर्धं लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये आस्माभिप्रच्छेदपदिं प्रजानां त्वय्यावतीर्णार्न उत्पादपत्कामः परिव्रजत्पदवीमास्ति दोहं चरिष्ये त्वां हृदि युञ्जन् विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अधाजनि मया तुभ्यं यदवोचं मृदं मुने एतन्मे जन्मलोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां सम्मदायात्मदर्शने एष आत्मपदो व्यक्तो नष्टकालेन भूयसा तं प्रवर्तयितुं देहम् इमं वृद्धि मया भृदम् गच्छ कामं मया पृष्टो मयि संन्यस्तकर्मणां जित्वा सुदुर्जयं मृत्युम् अमृतत्वाय मां भज मामात्मानं स्वयं ज्योतिर्सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य विशोको भयमृच्छसि मात्र आध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चादितरिष्यति मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः व्रतं स आस्तिदो मौनम् आत्मैकः शरणो मुनिः निसङ्गो व्यचरत् क्षोणीम् अनन्निनरदकेतनः मनो ब्रह्मणि युञ्जानो यत्तत्सदसदः परं गुणावभासे विगुण एकभक्त्यानुभाविते निरहङ्कृतिर्निर्ममश्च निर्द्वन्द्वः समददृक् स्वदृक् प्रत्यक् प्रशान्तधीर्धीरः प्रशान्तोर्मिरिवोदधिः वासुदेवे भगवति सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वभूतानि भगवत्यभिचात्मनि इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियुक्तेन प्राप्ता भागवती गतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने चतुर्विंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।